येनाक्षरसमन्वयमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिसूत्रकारं च प्रणतोऽस्मि मुनित्रयं श्रौत्रार्हन्ति च नैपुण्यैर्महर्षिभिः तोष्टूयमानो विबुधौ जयतेतरा। प्रकरणेऽस्मिन् इतः पर्यन्तम् अस्माकं प्रमाणे च इति सूत्रपर्यन्तम् अस्माभिः दृष्टम्। नमुल् प्रत्यय विषयः अनुवर्तते। प्रमाणे च इति सूत्रे तु तत्र अस्माभिः दृष्टं तत्रापि नमुल् प्रत्ययः विधीयते। तस्य तृतीयान्ते सप्तम्यन्ते च उपपदे धातोः नमुल् स्यात् प्रमाणे गम्ये इत्यर्थः। एतावत्पर्यन्तम् अस्माभिः दृष्टम्। अत्र घण्टिका इति शब्दः प्रयुक्तः अस्ति। तस्य विवरणमपि दत्तमस्ति। घण्टिका इत्युक्ते ह्रस्वः घण्टः घण्टिका इति उक्तं। तत्र तस्य विवरणमपि बालमनोरमायां दत्तं। द्व्यङ्गुलेनेति द्व्यङ्गुलेनेति इत्यत्र तत्र तत्पुरुषस्य अंकुले इति टच इति तत्र टच प्रत्ययान्तः शब्दः इत्यपि उक्तं। तत्र द्व्यङ्गुल शब्दः तत्पुरुषस्य अंकुले इति टच प्रत्ययान्तः तद्धित टच प्रत्ययान्तः शब्दः ईशः इति उक्तम्। एतावत्पर्यन्तं तस्य विवरणम् अभवत्। तदनन्तरं वयम् इदानीं प्रकृतम् अग्रे गच्छामः। अपादाने परीप्सायाम् इति अग्रिमं सूत्रम्। अपादाने परीप्सायाम् इति अस्ति। परीप्सा नाम त्वरा इत्यर्थः। परीप्सा नाम त्वरा। तत्र द्विपदं सूत्रम्। अपादाने अपादाने इति एकं पदं, परीप्सायाम् इति अपरं पदम्। परीप्सा इति त्वरा इत्यर्थः। परीप्सा इत्यस्य त्वरा इत्यर्थः। त्वरायाम् इति यत्र त्वरार्थः भवति, गम्यमानः भवति। त्वरार्थे गम्यमाने तदेव परीप्सायां गम्यमाने इति अस्ति। नमुल् इति अनुवर्तते। विषयः नमुल् प्रत्यय विधायक विधानविषयः नमुल् इति अनुवर्तते। कृत् इति अनुवर्तते। प्रत्ययः परश्च आद्युदात्तश्च धातोः इत्यादि यथा पूर्वं तत्र अधिकाराः। परीप्सा त्वरा परीप्सायां गम्यमानायाम् इत्युक्ते त्वरायां गम्यमानायां त्वरार्थः गम्यमानायाम् अपादाने उपपदे। अत्र उपपदं किञ्चित् भिन्नं। एतावत्पर्यन्तं कर्ता करणम् इत्यादिकम् आसीत्, कर्म आसीत्। अत्र अपादाने उपपदे इति अस्ति। अत्र उपपदम् अपादानकारकं भवति। तर्हि धातोः नमुल् प्रत्ययः भवति। तत्र एवमस्ति। सूत्रार्थः स्पष्टः। सूत्रार्थस्य विवरणे विषये तु इदानीं सरलः विषयः। तत्र पश्यतु, अपादाने उपपदे धातोः नमुल् स्यात् परीप्सायां गम्यमानायाम् इत्यर्थः। बालमनोरमायाम् अर्थः दत्तः अस्ति। अपादाने उपपदे धातोः नमुल् स्यात्। धातोः नमुल् स्यात् किं कदा? परीप्सायां गम्यमानायाम् इति उक्तम्। परीप्सार्थे गम्यमाने इत्यर्थः। तत्र त्वरां दर्शयितुम् अस्ति। एवं त्वरां दर्शयितुम् इति उक्तम्। तावदेव तत्र विवरणं कर्तव्यमस्ति। तस्मिन् विषये अपादाने उपपदे धातोः नमुल् स्यात् परीप्सायां गम्यमानायाम् इत्यर्थः। त्वरां दर्शयितुम् अस्तु। नाम
एवं तत्र तस्य उदाहरणं पश्यामः। परीप्सात्वरा शय्योत्थायं धावति इति तत्र एकम् उदाहरणं तत्र दत्तमस्ति। पश्यतु, शय्योत्थायं धावति तदा बहु एवमस्ति, यदा शीघ्रता अथवा त्वरा तेन कारणेन शय्यातः उत्थाय सत्वरं धावति इत्यर्थः। यदा बालकाः प्रातःकाले ट्यूशन् क्लास् वा किमपि यदा भवन्तः अपि कदाचित् 6:30 वर्गनिमित्तम् उत्थाय एवं धावति, शय्योत्थाय धावति इत्यर्थः। तस्य तत् वयं सर्वदा जानीमः, पश्यामः च। तत्र शय्यायाः उत्थाय धावति इति तस्य अर्थः। एवं नाम त्वरते यद् अवश्यं कर्तव्यम् अपि नापेक्षते। तत्र एतदपि उक्तमस्ति, तत्र शय्योत्थायं धावति इत्यत्र शय्योत्थानमात्रम् अपेक्षते इति अस्ति। तत्र एवं नास्ति, एवं नाम त्वरते यद् अवश्यं कर्तव्यम् अपि नापेक्षते, शय्योत्थानमात्रम् अपेक्षते। अवश्यं कर्तव्यम् इति नास्ति, तथार्थः नास्ति, परन्तु शय्योत्थानमात्रम् अपेक्षते इति उक्तं त्वरया इति तत्र किञ्चित् विवरणमस्ति। त्वरां दर्शयितुमः, त्वरा इत्युक्ते तत् किम् इति त्वरां दर्शयितुम् एतदस्ति। एवं नाम त्वरतेः यद् अवश्यं कर्तव्यमपि नापेक्षते, एवं किमपि नास्ति, शय्योत्थानमात्रम् अपेक्षते त्वरया। तावत्पर्यन्तं तत्र आवश्यकमस्ति, तावदेव विवरणं तत्र अस्ति। तदेव तत्र उक्तं, पश्यतु, त्वरां दर्शयितुमः एवं नाम इत्यादि इति तत्र तावदेव तस्य विवरणमस्ति। तर्हि अत्र विषयः एवमस्ति, शय्यायाः इति अपादानकारकं भवति चेत् शय्यायाः इति भवति। शय्यायाः इत्यस्य एकवारं स्थितिं पश्यामः। शय्या इति भवति। शय्या इति भवति चेत् तत्र शय्या शब्दः मूलतः प्रातिपदिकं शय्या इति मूलतः ङस् प्रत्ययः इत्युक्ते पञ्चमी एकवचनस्य तत्र ङस् प्रत्ययः। ङस् प्रत्यये पुनः किं भवति, तत्र उत्थाय इति भवति, ङस् प्रत्ययः भवति। उत्त उपसर्गपूर्वक स्थाधातु, शय्या ङस् शय्योत्थायं धावति इति अस्ति। तर्हि उत्थायम् इति अस्ति खलु, स्थाधातु, उत्त स्थाय स्थाधातु। एकक्षणं, स्थायधातु पृथक् लिखामि। तर्हि उत्त इति भवति, तदनन्तरम् एवं स्थितिः भवति। तस्मात् केवलम् एतावत् दर्शनीयमस्ति। इदानीम् अन्यत् भवन्तः जानन्ति, अन्यप्रक्रिया एवं तत्र अम् इति भवति। शय्या ङस् उत्त स्था अम् इति भवति। तर्हि अन्य सर्वं यथा पूर्वं तत्र भवति। अपादाने परीप्सायाम् इति नमुल् आकारान्तधातुः अस्ति, आकारान्तधातुः अस्ति इति कृत्वा तत्र किं भवति, शय्योत्थायम् इति भवति खलु रूपम्। आतो युक्चिन् कृतोः इति, आतो युक्चुन् कृतोः इति सूत्रेण युकागमः भवति। युकागमः भवति चेत् स्था य अम् इति स्थायम् इति भवति। उत्त प्लस् स्थायं तत्र उत्थायम् इति भवति। तत्र सकारस्य सकारस्य तत्र लोपे उत्थायम् इति भवति। तत्र एवं तत्र स्थितिः अस्ति, उत्थायम् इति तत्र प्रक्रिया भवति। अन्यत् किमस्ति, अग्रे पुनः किमस्ति, अग्रिमं सूत्रं वयं पश्यामः। द्वितीयायाम् इति सूत्रमस्ति। द्वितीयायाम् इति सूत्रं, द्वितीयायाम् इति द्वितीयायां च इति अस्ति। चकारग्रहणेन तत्र परीप्सायाम् इत्येव इति अर्थः स्वीकरणीयः। तदेव परीप्सायाम् इत्येव इति अस्ति। द्वितीयायां च इति द्विपदं सूत्रं। तत्र पश्यामः, द्वितीयायां च द्वितीयान्ते उपपदे धातोः नमुल् इत्यर्थः इति अस्ति। तत्र
विवरणं दत्तमस्ति। बालमनोरमायाम् अर्थः दत्तः अस्ति। काशिकां पश्यामः। द्वितीयायां च, द्वितीयायाम् इति सप्तमी एकवचनं, च इति अव्ययं, परीप्सायां नमुल् कृत् इति त्रयाणां पदानाम् अनुवृत्ति, अन्य सर्वं यथा पूर्वं। द्वितीयान्ते उपपदे परीप्सायां गम्यमानायां त्वरा इति विषयः अत्रापि अस्ति, परन्तु उपपदम् अपादानं न भवति, तस्मिन् स्थाने द्वितीयान्तशब्दः। द्वितीयान्ते उपपदे परीप्सायां गम्यमानायां धातोः नमुल् प्रत्ययः भवति इति अस्ति। एवं तत्र सूत्रार्थः काशिकायां। सिद्धान्तकौमुद्यां तु केवलं परीप्सायाम् इत्येव इति दत्तमस्ति। तस्य अर्थः बालमनोरमायां तद्दत्तमस्ति। पश्यतु, अत्र द्वितीयान्ते उपपदे धातोः नमुल् इत्यर्थः। परीप्सायाम् इति तु अस्ति एव, तेन कारणेन तत्तु तत्र लिखितं नास्ति। द्वितीयान्ते उपपदे परीप्सायां गम्यमानायां धातोः नमुल् इत्यर्थः इति तस्य पूर्णार्थः भवति। तावत्पर्यन्तं तस्य विवरणं तावदेव अस्ति, तावत् तस्य विवरणम् अस्ति। तत्र पश्यामः, किं तत्र उदाहरणं दत्तमस्ति इति पश्यतु। तत्र एवमस्ति, यष्टिग्राहं युध्यन्ते, लोष्टग्राहं युध्यन्ते इति वाक्यद्वयं तत्र दत्तमस्ति। यष्टिग्राहं युध्यन्ते, यष्टिग्राहं युध्यन्ते इत्युक्ते तत्र किमस्ति, तत्र यष्टिं स्वीकृत्य तत्र किं कुर्वन्ति, त्वरया तत्र किं करणीयम्, अन्य आयुधानि स्वीकर्तुं न शक्यन्ते, तत्र किं कुर्वन्ति, यष्टिं स्वीकृत्य तत्र युध्यन्ते। यष्टि इति नाम किं वदामः, काष्ठः, काष्ठस्य किं लाठी इत्यादिकं यद् वदति तादृशं यष्टिग्राहं युध्यन्ते इति। तादृशं दण्डं स्वीकृत्य परस्परं युद्धं कुर्वन्ति इत्यर्थः। त्वराकारणेन तत्र युद्धाय तत्र त्वराकारणेन कलहाय त्वरा, तस्मात् यत्किमपि हस्ते प्राप्तं तत् स्वीकृत्य युध्यन्ते इत्यर्थः। तदेव लोष्टग्राहम् इत्यत्रापि त्वरा, शीघ्रतायाः कारणेन लोष्टः, लोष्टं नाम पाषाणखण्डः, शिलाखण्डः, लोष्टं तत् स्वीकृत्य परस्परं युध्यन्ते इत्यर्थः। तत्र उभयत्रापि अनुप्रयोगः एवमस्ति, ग्रहधातुः अस्ति, युद्धधातुः अस्ति। तत्र ग्रहधातु अनन्तरं युद्धधातु, सर्वत्र समानकर्तृकयोः पूर्वकाले इति विषयः तु अस्ति एव। कर्ता तु एकः एव, अनन्तरं एका पूर्वकालक्रिया, अपरा अनन्तरक्रिया, अर्थात् यष्टिग्रहणं पूर्वकालक्रिया, युध्यन्ते इति अपरकालक्रिया, कर्ता तु समानः। तर्हि समानकर्तृकयोः पूर्वकाले इति तु विषयः अस्ति एव अत्र। यष्टिग्राहं युध्यन्ते, ग्रहधातु युद्धधातु। तर्हि यष्टि अम्, कारणं तत्र द्वितीया अस्ति, यष्टिं गृहीत्वा इत्यर्थः न, यष्टिं गृहीत्वा युध्यन्ते इति यष्टिग्राहं युध्यन्ते त्वरया। त्वरार्थः गम्यमानः अस्ति तत्र, तद् महत्त्वपूर्णं, त्वरार्थः गम्यमानः अस्ति। तत्र तर्हि त्वरार्थः अत्र गम्यमानः अस्ति। तदनन्तरं पुनः पश्यामः वयं तत्र यष्टिग्राहं युध्यन्ते, यष्टि अम् युध, यष्टि अम् युध नमुल् इति भवति, नमुल् प्रत्ययः भवति। तर्हि एवमेव पूर्वं यथा अस्माभिः कृतं तद्वदेव अत्रापि भवति। अत्र यष्टि इति भवति, तदनन्तरं द्वितीय एकवचनप्रत्ययः यष्टि, अनन्तरं ग्रहधातु, तस्मात् अनेन सूत्रेण नमुल् इति स्थितिः। अन्य सर्वं यथा पूर्वं, यष्टि अम् ग्रहणमुल् इति स्थिते वयं जानीमः। तत्र अदौ उपधायाः इति उपधावृद्धिः भवति, उपधावृद्धिः भवति चेत् ग्रह इत्यस्य स्थाने ग्राह इति भवति। ग्राह अम् ग्राहं, यष्टि अम् ग्राह अम् यष्टिग्राहम् इति समासः, उपपदसमासः भवति। तत्र एवं तस्य विवरणम् अस्ति। तावद् तत्र विवरणम्।
अग्रे गच्छामः। अग्रिमं अग्रिमं सूत्रं प्रति गच्छामः वयम्। इदं सूत्रं समाप्तम्। अपगुरो नमुलि इति सूत्रम्। अपगुरो नमुलि इति सूत्रमस्ति। तत्र किमस्ति? अपगुरो नमुलि इत्यत्र पश्यामः वयं। तत्र गुरी इति धातुः अस्ति। गुरी उद्यमने इति धातुः। गुरी उद्यमने इति धातुः अस्ति। पश्यतु, एतदस्ति, पश्यतु, गुर, गुरी उद्यमने इति तुदादिगणे अस्ति। गुरते, गुरते, गुरेते, गुरन्ते, गुरसे, गुरेथे, गुरध्वे इति तत्र एवं धातुः अस्ति। तस्य पश्यतु, यदा किञ्चित् प्रयत्नं करोति, श्रमं करोति इत्याद्यर्थे गुरु धातुः अस्ति। तदेव उद्यमनम् इति अस्ति। गुरते इति अस्ति। तस्मिन् अर्थे किं भवति? गुरि उद्यमने इत्यस्य प्रकरणं भिन्नमस्ति। आनुषङ्गिकं सूत्रमस्ति तत्र। कारणं षष्ठाध्यायस्य प्रथमपादस्य सूत्रमेतत्। तत्र भवन्तः सूत्रसङ्ख्यां पश्यन्तु। विषयः परिवर्तितः। आनुषङ्गिकं सूत्रम् अत्र नमुल् प्रत्यय विधायकं तु नास्ति। अत्र किं भवति? एचः आत् स्यात् इति उक्तम्। एच् इत्यस्य स्थाने एचः स्थाने आकारादेशः विधीयते इत्यर्थः। अपगुरो नमुलि इति अस्ति। अपगुरः, अपगुरः इति अस्ति तत्र। अप उपसर्गपूर्वक गुर इति अस्ति। तदेव अपगुर इति अस्ति। तदेव गुरी उद्यमने इत्यस्य धातोः अपपूर्वस्य नमुलि परतः एचः स्थाने विभाषा आकारः आदेशः भवति इति सूत्रार्थः। भवन्तः द्रष्टुं शक्नुवन्ति। गुरी उद्यमने इत्यस्य धातोः अपपूर्वस्य इति अपपूर्वस्य, अपपूर्वस्य गुरी इत्यस्य नमुलि परतः, नमुल् प्रत्यये परे एचः स्थाने विभाषा आकारः स्यात् इति उक्तं तत्र। तत्र एवमस्ति। एचः स्थाने, धातोः एचः स्थाने किं भवति? आकारः आदेशः भवति इति सूत्रार्थः। नमुल् परे अस्य अपकारं युध्यन्ते इति अस्ति। विकल्पेन आदादेशः। अस्य अपकारं युध्यन्ते इति। तत्र एवमस्ति। असि अपकारं युध्यन्ते इति अस्ति। तत्र किं तस्य आशयः एवमस्ति। यदा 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 खड्गः खड्गं स्वीकृत्य तत्र किं कुर्वन्ति इति, खड्गं स्वीकृत्य युद्धं कुर्वन्ति इत्यर्थः। अस्य अपकारम् असि अपकारं युध्यन्ते इत्यस्य। तत्र असिं स्वीकृत्य, असिम् अपकारम् इति अस्य अपकारम् इति तत्र भवति। असिं स्वीकृत्य, असि इति भवन्तः जानन्ति। असि इत्युक्ते खड्गः इत्यर्थः। खड्गः इत्यर्थः। तत्र स्वीकृत्य युद्धं कुर्वन्ति इति अस्ति अर्थः। असि इति भवति। असि अम्, असिं स्वीकृत्य युद्धं कुर्वन्ति। तर्हि तत्र एवं भवति खलु। तत्र एतद् समासेन अस्य अपकारम् इति भवति। अस्ति इति भवति। द्वितीया अम् भवति। अनन्तरं किं भवति? गुरि, गुर्, गुरि इत्युक्ते तत्र अवशिष्यते गुर् इति धातुः भवति। अम् इति प्रत्ययः भवति। नमुल्, नमुल्। तत्र पश्यतु। असि अम् गुर इत्यस्य लघुपथगुणः भवति। लघुपथगुणः भवति चेत् गो इति भवति। गोर अम् इति भवति। देन् असि अम् गो इति ओकारः एच् अस्ति। इदानीं
गो इति ओकारः तद् एच् अस्ति तर्हि गुरुधातोः एचः स्थाने आत् आदेशः विकल्पेन भवति इति उक्तं तर्हि गा इति भवति वैकल्पिकमस्ति तर्हि अम् इति भवति इदानीं उपपदसमासः उपपदसमासे सुबोधातु प्रातिपदिकयोः इति तत्र अकारस्य अम् इति प्रत्ययस्य लोपे असि गारम् इति भवति तत्र सन्धि भवति तर्हि अस्य गारम् इति तत्र भवति इति एकं रूपं भवति क्षम्यताम् अहम् अस्य गारं नास्ति अस्त्यापकारम् इति भवति आम् तत्र अपपूर्व इति अस्ति खलु अहं किञ्चित् तद् मम अनवधानेन अहम् एतदपि अस्ति खलु एतदस्ति तत्र अपगोर इति अस्ति आम् तद् एतद् भवति एवं करणीयमस्ति क्षम्यताम् तर्हि एतद् मिलित्वा तत्र किं भवति एवं भवति अस्यपकारम् इति एकं रूपं भवति अस्यपकारं युध्यन्ते इति एकं रूपं यदि ओकारस्य स्थाने एचः स्थाने आकारः न भवति तत्र विकल्पः न भवति तर्हि किं भवति अस्योपकारम् अस्यपगोरम् इति रूपं भवति अस्यपगोरम् इति इदानीं रूपम् अत्र अस्ति पश्यतु अस्यपगोरम् इति तत्र दृश्यते अस्यपगोरम् इति तत्र रूपं भवति इति रूपद्वयं तत्र अस्ति अस्यपगारम् इत्यपि अस्ति अस्यपगोरम् इत्यपि अस्ति एवं द्विधा रूपाणि तत्र भवन्ति इति रूपद्वयं तत्र उदाहरणाय दत्तमस्ति एतावदेव तस्य विवरणमस्ति रूपद्वयं तत्र उक्तं गुरि उद्यमने इत्यस्य एचः वा आत्स्यात् नमुलि अस्यपगारं युध्यन्ते अस्यपगोरं युध्यन्ते इति रूपद्वयं तत्र दत्तमस्ति तत्र एवमस्ति अपगुरो नमुलि इति सूत्रं तत्र समाप्तं तदनन्तरम् अग्रिमं सूत्रमस्ति स्वाङ्गे अध्रुवे इति अग्रिमं सूत्रं स्वाङ्गे अध्रुवे इति अस्ति द्वितीयायाम् इत्येव इति उक्तं विषयः द्वितीयायाम् इत्येव न ध्रुवम् अध्रुवम् इति अस्ति न ध्रुवम् अध्रुवं तस्मिन् अध्रुवे इति सप्तम्यन्तम् इति अस्ति स्वाङ्गे इति सप्तम्यन्तम् इति तत्र पश्यतु सूत्रं पश्यतु तत्र स्वाङ्गे अध्रुवे नमुल् द्वितीयायां कृत् इति अस्ति अध्रुवे स्वाङ्गवाचिनि द्वितीयान्ते उपपदे धातोः नमुल् प्रत्ययः भवति तत्र अध्रुवे स्वाङ्गवाचिनि इति अस्ति स्वाङ्गवाची भवति परन्तु तद् अध्रुवं भवति तत्र ध्रुवम् अध्रुवम् इति विषये किञ्चित् अस्ति अध्रुवम् अङ्गम् अनन्तरं ध्रुवम् अङ्गम् इति भिन्नमस्ति यत्र येन तत्र अध्रुवम् इति किमस्ति वस्तुतः ध्रुवम् अध्रुवम् इत्यस्य भेदः अस्ति ध्रुवम् अङ्गम् अध्रुवम् अङ्गम् इति अङ्गप्रकारद्वयम् येन अङ्गेन विना जीवनं न भवति तद्ध्रुवम् अङ्गेन विनापि जीवितुं शक्यते तादृशाङ्गम् अध्रुवम् यदा शिरः ध्रुवं किमर्थं शिरसा विना तु जीवनं न भवति परन्तु हस्तः वा पादः वा तादृश अक्षी वा तादृशमङ्गम् अध्रुवं किमर्थं तैः तेन अङ्गेन विनापि जीवनं भवति जीवितुं शक्यते तर्हि तादृश अङ्गद्वयम् इति अस्ति
तत्र तदेव यस्मिन् अंगे छिन्नेपि प्राणी न म्रियते तद् अध्रुवम् इति तस्य अर्थः। पश्यतु, यस्मिन् अंगे छिन्ने अपि प्राणी न म्रियते तद् अध्रुवम्। यस्मिन् अंगे छिन्ने प्राणी म्रियते तद् ध्रुवम् इति ध्रुवम् अध्रुवम् इति एवमस्ति। तर्हि अध्रुव अंगविषयः भवति अत्र। अत्र उपपदं किं भवति? अध्रुव अंगविषयः भवति। अध्रुवे स्वांगवाचिनि द्वितीयान्ते उपपदे। द्वितीयान्त शब्दः अंगवाची। कीदृश अंगवाची? अध्रुव अंगवाची। अर्थात यस्मिन् अंगे छिन्नेपि प्राणी न म्रियते तादृशम् अंगम्। तर्हि तादृश संदर्भे निमित्ते उपपदे धातोः नमुल् प्रत्ययः भवति इति उक्तं तथा। भ्रूविक्षेपं कथयति इति अस्ति उदाहरणं। भ्रूविक्षेपं कथयति इति उदाहरणं। भ्रूविक्षेपं कथयति इत्युक्ते किमस्ति? यदा केचन वार्तालापसन्दर्भे यदा भ्रुकुटीनां किञ्चित् इतस्ततः किं तदा कृत्वा वार्तां करोति, भ्रूविक्षेपं करोति इत्यर्थः। एवमेव दर्शयति। भ्रूविक्षेपं कथयति। प्रयोगः अस्ति एवं एतत् सर्वं धातो भाषायां प्रयोगः भवति। तेन कारणेन एतत् सर्वं पाणिनिना अत्र निष्पादितम्। एतत् सर्वं प्रयोगः एषः। भ्रूविक्षेपं कथयति। भ्रू अस्ति। भ्रू इति एवम् अध्रुवाङ्गवाची अस्ति। कारण भ्रू इति ध्रुवं नास्ति, ध्रुवमङ्गं नास्ति, अध्रुवमङ्गम् अस्ति। तर्हि भ्रूविक्षेपेण सह कथयति इत्यर्थः। तस्मिन् अर्थे तत्र किं भवति? भ्रू अं वि उपसर्गपूर्वक क्षिप धातु तदनन्तरं कथ धातु। अर्थात् तत्र अनुप्रयोगः कथ धातोः अनुप्रयोगः। कथ वाक्यप्रबन्धे इति धातुः अस्ति। कथयति। कथयति इति कुत्र भवति? चुरादिप्रकरणे भवति, चुरादिगणे भवति। कथ धातु वाक्यप्रबन्धे इति अस्ति कथ धातुः अर्थः। अत्र किमस्ति? अत्र प्रक्रियादृष्ट्या तु किमस्ति? तत्र द्वितीयान्तशब्दः अध्रुववाची। तर्हि किं भवति? भ्रू इति शब्दः। भ्रुवम्। भ्रू अम् इति भवति। वि इति उपसर्गः। क्षिप धातु अनेन सूत्रेण नमुल् इति स्थितिः अस्ति। अन्यत् सर्वं समानमस्ति। भ्रू इति भवति, विक्षिप विक्षेप इति भवति। गुणः भवति चेत् विक्षेप इति भवति। विक्षेप इति भवति। तदनन्तरम् अम् इति भवति। तर्हि भ्रूविक्षेपम् इति तत्र प्रातिपदिकं। तस्मात् सुप्रत्ययः। अन्य सर्वं यथा भवति। एवं भवति। भ्रूविक्षेपम् इति प्रातिपदिकं भवति। अत्र एतावत् अस्ति। भ्रूविक्षेपं कथयति इति पश्यतु। अन्य सर्वं मया प्रतिपादितं। तत्र किमस्ति? अध्रुवे इति किम् इति उक्तं। तत्र अध्रुवे इति किमर्थं? ध्रुववाची भवति चेदेव नमुल् भवति, अन्यथा न भवति। यदा पश्यतु, शिरः उक्षिप्य इति भवति। शिरः उक्षिप्य कथयति। कारण तत्र तु एतत् नास्ति, अम् प्रत्ययः नास्ति। शिरः उक्षिपम् इति रूपं न भवति। किमर्थम् इति नास्ति? तत्र शिरः इति ध्रुवमङ्गम्। शिरः इति ध्रुवमङ्गम्। तेन कारणेन तत्र नमुल् न भवति। तदेव दर्शयति। तत्र येनाङ्गेन विना न जीवनं तद्ध्रुवम् इति उक्तं। ध्रुवशब्दस्य विवरणं दत्तं तत्र। येनाङ्गेन विना न जीवनं तद्ध्रुवम् इति अस्ति। तर्हि शिरः उक्षिप्य इत्यत्र नमुल् न भवति। तत्र तु त्वा इत्यस्य स्थाने ल्यप् एवम्
क्षिप्य इति तत्र रूपं भवति, नमुल् न भवति। कारणं तत्र शिरः नास्ति चेत् प्राणी जीवितुं न शक्नोति इति तद्ध्रुवम्। एवं तस्य विवरणमस्ति। तदा पुनः अग्रिमं सूत्रमस्ति परिक्लिश्यमाने च इति अग्रिमं सूत्रम्। परिक्लिश्यमाने च इति अग्रिमं सूत्रम्। तत्र किमस्ति? परिक्लिश्यमाने च परितः सर्वतः क्लिश्यमानः इति परितः क्लिश्यमानः परिक्लिश्यमानः इति अस्ति। परितः इत्युक्ते सर्वतः इत्यर्थः। परितः इत्युक्ते सर्वतः इत्यर्थः। परितः क्लिश्यमानः परिक्लिश्यमानः इति तत्र विग्रहवाक्यमस्ति। तर्हि तत्र पुनः किमस्ति तत्र विवरणम् इति पश्यामः। परितः क्लिश्यमानः परिक्लिश्यमानः तस्मिन् इति सप्तमी एकवचने परिक्लिश्यमाने इति प्रयोगः। परिक्लिश्यमाने सर्वतः विबाध्यमाने स्वांगे द्वितीयान्ते नमुल् स्यात् इति तत्र सिद्धान्तकौमुद्यां सूत्रम्। परिक्लिश्यमाने अर्थात् सर्वेभ्यः भागेभ्यः क्लेशः भवति तादृशम् इत्यर्थः। तदेव सर्वतः परिक्लिश्यमानः इति चतुर्षु भागेषु। तदा पूर्णं कष्टम् अनुभूय इत्यर्थः। तादृशे अर्थे तदेव तत्र परिक्लिश्यमाने स्वाङ्गवाचिनि द्वितीयान्ते उपपदे धातोः नमुल् प्रत्ययः इति तस्य अस्ति। परिक्लेशः नाम परिक्लेशः सर्वतो विबाधनं दुःखनम् इत्यर्थः। परिक्लेशशब्दस्य अर्थः काशिकायां तत्र दत्तमस्ति। परिक्लेशः सर्वतः विबाधनं। सर्वतः विबाधनम् इत्युक्ते दुःखनम् इत्यर्थः। वेदना तस्य एवमस्ति। तदेव सिद्धान्तकौमुद्यां दत्तं सर्वतः विबाध्यमाने स्वाङ्गे द्वितीयान्ते नमुल् स्यात्। तत्र एवमस्ति उरः प्रतिपेशं युध्यन्ते इति दत्तमस्ति। उरः प्रतिपेशं युध्यन्ते। उरः प्रतिपेशं युध्यन्ते इति यस्य कः अर्थः? उरः प्रतिपेशं युध्यन्ते इत्युक्ते सम्पूर्णम् उरः सह कष्टं दत्वा युद्धं करोति इत्यर्थः। उरसः तत्र उरोभागस्य कृष्णम् उरः पीडयन्ति इत्यर्थः। कृष्णम् उरः पीडयन्ति इत्यर्थः। तादृश दुःखेन युद्धं करोति इत्यर्थे उरः प्रतिपेशं युध्यन्ते इति धातुद्वयं तत्र धातुद्वयं किं किम् अस्ति तत्र प्रथमधातुः अस्ति, पृषधातुः अस्ति, अनुप्रयोगः युद्ध धातोः अनुप्रयोगः अस्ति। प्रथमधातु पूर्वकालिकधातु पृषधातु, द्वितीयधातु अनुप्रयोगधातु युद्ध। एवं तत्र उरस् उरः इति तत्र द्वितीया अस्ति। द्वितीया एकवचनम् अस्ति। स्थितिं दर्शयामि। तत्र किं भवति? उरः उरस् इति भवति। उरः इति तत् मूलशब्दः प्रातिपदिकं नाम उरस् इति प्रातिपदिकं। द्वितीयान्तशब्दः अम् इति भवति। तदनन्तरं प्रति इति उपसर्गः, विषधातु तस्मात् नमुल् इति स्थितिः अस्ति। एवं स्थितिः अस्ति। अन्यत् सर्वं समानं। तत्र यदा उरस् अं प्रति पिष पुगन्तलघुपदस्य गुणः प्रतिपेश अं प्रतिपेशम् इति अस्ति। प्रतिपेशम् इति अस्ति। उरस् अं तेन सह समासः
उरः प्रतिपेशम् इति रूपं भवति। उरः प्रतिपेशं किं करोति? युध्यते, युध्यन्ते इत्यर्थः। कृष्णम् उरः पीडयन्तः इत्यर्थः। तत्र उरोविदारं प्रतिचस्करे नखैः इति एकं तत्र कुतश्चित् काव्याद् उद्धृतमस्ति। तत् एकं वाक्यं तत्र दत्तमस्ति। पश्यतु, उरोविदारमिति उरोविदारं प्रतिचस्करे इति। उरोविदारम् इत्युक्ते कृष्णम् उरः इत्यर्थः। प्रतिचस्करे इति तस्य कृविक्षेपे प्रतिपूर्वात् कर्मणः लिट् इति अर्थः। प्रतिपूर्वात् कर्मणि लिट् इति लिट् लकारः तत्र प्रतिचस्कार इति अस्ति। प्रति इति उपसर्गः, तस्मात् कृ धातु, कृविक्षेपे इति धातु, कृविक्षेपे इति धातोः प्रतिचस्कर इति रूपमस्ति। तस्य केवलं परिचयार्थं तत्र उरोविदारं प्रतिचस्करे नखैः इति काव्यप्रयोगः। तत्र कर्म उपपदे विपूर्वक दृ धातोः नमुल् इति कृत्वा विदारम् इति रूपं तत्र दत्तमस्ति। किमस्ति? विपूर्वक उरोविदारम् इति अस्ति। उरस् अम् विपूर्वक किं भवति? दृ धातु, तस्मात् नमुल अचोञ्यणिति वृद्धि, तर्हि दृ इत्यस्य स्थाने दार, दार अम् दारम् इति उरोविदारम् इति रूपं तत्र अस्ति। कुत्रचित् कस्मात् काव्यात् इति न जानामि, परन्तु तत् ततः स्वीकृत्य दत्तमस्ति। अत्र एतदस्ति, एतस्य विशेषप्रयोगः अत्र एतदर्थमस्ति, ध्रुवस्वाङ्गात् नमुल् कर्तुम् अस्ति। अन्यथा एतस्य आवश्यकता नास्ति। अन्यथा तु पूर्वसूत्रेणैव तद् भवति स्म स्वाङ्कवाचिनि अत्र, परन्तु अत्र ध्रुव शब्दादपि भवति एतादृशे अर्थे। कारणम् अत्र उरः, उरसः विना जीवितुं न शक्यते। तद् ध्रुवमङ्गं, ध्रुवमङ्गमस्ति। तस्मादेव तत्र ध्रुवः ध्रुवार्थमिदम् इति उक्तम्। ध्रुवार्थमिदम् इत्युक्ते तस्य एवम् आशयः, उरः विना जीवनाभावात् उरः ध्रुवमिति भावः इति तत्र एतदेव पश्यतु। ननु उर प्रतिपेशम् इत्यादौ स्वाङ्गत्वादेव पूर्वसूत्रेणैव सिद्धम् इत्यत आह ध्रुवार्थमिति। उरः विना जीवनाभावात् उरः ध्रुवमिति भावः। पूर्वसूत्रेण अध्रुव अंगवाचिनः अंगवाचिनि उपपदे इति अस्ति। अत्र तथा नास्ति। अत्र तु ध्रुव अंगवाचिनि उपपदे इत्येतदर्थम् इदं सूत्रम् आरब्धम् इति तस्य विवरणम् अस्ति। तदेव ध्रुवार्थमिदम् इति वाक्यं तत्र दत्तमस्ति। एतद् वाक्यम् अत्र अस्माभिः इदानीं चर्चा। ध्रुवार्थमिदम् इति वाक्यम्। एतदेव तस्य विवरणम् अस्ति। एतेन सह तस्य सूत्रस्य विवरणमपि तत्र अस्ति। अग्रिमं सूत्रं तत्र विषि पति पदि स्कन्दां व्याप्यमाना सेव्यमानयोः इति अग्रिमं सूत्रम्। तत्र उदाहरणानि अधिकानि सन्ति इति कृत्वा किञ्चित् दीर्घं सूत्रमस्ति। तत्र पश्यामः वयम्। पश्यतु। विशिपतिपदि स्कन्दां व्याप्यमाना सेव्यमानयोः। सूत्रस्य उच्चारणम् एवमस्ति। विशिपतिपदि स्कन्दां व्याप्यमाना सेव्यमानयोः। चत्वारः धातवः तत्र सन्ति। तत्र विशि पति पदि स्कन्द इति चत्वारः धातवः। विशिश्च पदिश्च पदिश्च स्कन्द च तेषाम् इतरेतर योगद्वन्द्वः। विशिपति पदि स्कन्दः तेषाम् इति विशिपति पदि स्कन्दाम्
इति तत्र षष्ठी बहुवचनं। व्याप्यमानः आसेव्यमानः, व्याप्यमानं च आसेव्यमानं च इति तत्र विग्रहवाक्यं। व्याप्यमानं च आसेव्यमानं च तयोः व्याप्यमान आसेव्यमानयोः इति अस्ति। तत्र एवमस्ति। तर्हि व्याप्यमानार्थे आसेव्यमानार्थे, आसेव्यमानम् इति तत्र क्रियायाः पौनःपुण्यम् आसेवा इति अस्ति। अभ्यावृत्ति अर्थात् एका क्रिया आभीक्षणार्थः इति वयं वदामः खलु। तत्र पौनःपुण्येन यदा तत्र एक एव क्रिया वारं वारं करोति, क्रियायाः पौनःपुण्यम् आसेवा इति अस्ति। तर्हि द्वितीयान्ते उपपदे विष्यादिभ्यः धातुभ्यः नमुल् प्रत्ययः भवति। कस्मिन् अर्थे गम्यमाने? एकं व्याप्यमाने अर्थे गम्यमाने, अपरं तु पौनःपुण्ये अर्थे गम्यमाने इति। आसेव्यमाने अर्थे गम्यमाने इति अस्ति सूत्रार्थः। द्वितीयान्ते उपपदे के धातवः? विषि, पति, पदि, स्कन्द एतेभ्यः धातुभ्यः तत्र किं भवति? धातोः एतेभ्यः धातुभ्यः नमुल् प्रत्ययः भवति। कस्मिन् अर्थे गम्यमाने? एकं तु व्याप्ये गम्यमाने, अपरं तु आसेव्ये गम्यमाने। पश्यामः सिद्धान्तकौमुद्यां किं लिखितमस्ति इति। पश्यतु, द्वितीयाव्याम् इत्येव तत्तु स्पष्टम्। अर्थात् द्वितीयान्ते उपपदे विष्यादिभ्यः नमुल् स्यात् व्याप्यमाने आसेव्यमाने च अर्थे गम्ये इति उक्तम्। गेहादिद्रव्याणां विष्यादिक्रियाभिः साकल्येन सम्बन्धः व्याप्तिः। तत्र शब्दद्वयस्य अर्थः, अर्थात् तत्र शब्दद्वयमस्ति। व्याप्यमानम् इति शब्दः अस्ति, आसेव्यमानम् इति शब्दः अस्ति। तर्हि प्रथमं व्याप्तिः नाम का इति प्रतिपादयति। तत्र उक्तं गेहादि, तत्र गे गृहम् इत्यादि द्रव्याणां विष आदि क्रियापदेन सह तत्र पूर्णतया सम्बन्धः भवति, तत्तु व्याप्ति इत्युच्यते। इत्युक्ते तत्र एवमस्ति, तस्य आशयः एवमस्ति। गृहं गृहं गत्वा प्रविशति, गृहं गृहं प्रविशति इति व्याप्ति। यदा गृहं गृहं प्रविशति अथवा गृहं गत्वा गत्वा तत्र इत्यर्थः। गृहं गृहं गत्वा इति वा गृहं गत्वा गत्वा इति वा इत्यादि अर्थेषु तद् व्याप्ति इति तस्य प्रयोगः। तस्य विवरणं दत्तमस्ति, तदेव विवृतं। गेहादिद्रव्याणां विष्यादिक्रियाभिः साकल्येन सम्बन्धः। साकल्येन इति पूर्णतया, परिपूर्णतया। यदा एकः गच्छति, किमपि वक्तुं गच्छति, तर्हि एकः गल्ली मध्ये गच्छति, तत्र विधि, तत्र 5 गृहाणि सन्ति अथवा 10 गृहाणि सन्ति, सः प्रतिगृहं गत्वा तत् कथयति इति चिन्तयतु। तर्हि गृहं गृहं गत्वा इति भवति, तदेव व्याप्ति इत्यर्थः। वयं व्याप्तिविषये तत्र वीप्सा इति वयं पठितवन्तः। कुत्र कारकप्रकरणे वयं पठितवन्तः, जानन्ति। वृक्षं वृक्षं प्रति सिञ्चति इत्यादि उदाहरणानि वयं तत्र दृष्टवन्तः। आसेव्यमानशब्दः अस्ति। आसेव्यमानशब्दस्य अर्थः अस्ति क्रियायाः पौनःपुण्यम् आसेवा इति उक्तम्। अर्थात् एका एव क्रिया, तस्य वारं वारं भवति। अत्र एकं वैशिष्ट्यमस्ति। सामान्यतः यत्र क्रियायाः पौनःपुण्यं भवति तत्र द्वित्वं भवति। वयं जानीमः नित्यवीप्सयोः इति सूत्रमस्ति। तस्य नित्यवीप्सयोः इति सूत्रानुसारं तत्र किं भवितुमर्हति? पश्यतु, तत्र नित्ये च अर्थे वीप्सायां च यद् वर्तते तस्य द्वे भवतः इति नियमः अस्ति। तत्र द्वित्वं भवति। वृक्षं वृक्षं सिञ्चति इति द्वित्वं भवति। अत्र द्वित्वं न भवति, अत्र द्वित्वविषयः नास्ति।
अन्यथा तत्र द्वित्वं भवति। यत्र वीप्सार्थः भवति तत्र द्वित्वं भवति। अत्र तथा नास्ति। तद् एतस्य वैशिष्ट्यं। तदेव तत्र उक्तं, भवन्तः पश्यन्तु, नित्यवीप्सयोः इति सूत्रेण इति द्वित्वं तु न भवति इति भवति। समासेनैव स्वभावतः तयोः उक्तत्वात् इति उक्तं। तत्र किमस्ति, तत्र विशेषतया नित्यवीप्सयोः इति द्वित्वं तु अत्र न भवति। समासेन तत्र नित्यवीप्सादि अर्थम् उक्तं भवति इति कारणेन पुनः उक्तार्थानाम् अप्रयोगः इति तत्र पुनः तस्य द्वित्वं न भवति। अत्र समासेन तत् कार्यं सिद्ध्यति। समासेनैव स्वभावतः तयोः उक्तत्वात्, अर्थात् तत्र किमस्ति, नित्यमिति अथवा वीप्सा इति अर्थयोः समासेनैव अत्र कथयति। तस्मात् यदि एकवारम् उक्तं भवति समासेन, तर्हि तत्र उक्तार्थानाम् अप्रयोगः इति नियमः। उक्तार्थानाम् अप्रयोगः इति नियमानुसारं पुनः तस्य द्वित्वस्य आवश्यकता नास्ति। पुनः द्वितीयः प्रश्नः एवमस्ति, तत्र वयम् एवं जानीमः, तत्र आभीक्ष्णे नमुल्च इति सूत्रं वयं पठितवन्तः पूर्वं। यत्र पौनःपुन्यं भवति तत्र नमुल् प्रत्ययः भवति इति स्मारम् इत्यादि उदाहरणानि वयं पूर्वं दृष्टवन्तः। तर्हि पुनः किमर्थम् अत्र इति प्रश्नः। पौनःपुन्यमित्यर्थे आसेवार्थः, पौनःपुन्यार्थे वयं पूर्वं तत्र कृतवन्तः। आभीक्ष्णे नमुल् इति सूत्रं वयं पठितवन्तः पूर्वं। तर्हि पुनः किमर्थं? तस्य उक्तमेव, तस्मिन् विषये विवरणं करोति। यद्यपि आभीक्ष्णे नमुल् उक्त एव, तथापि असदिः आसेवार्थक नमुली आभीक्ष्णे नमुलः तृतीया प्रभृतीनि इत्यत्र संग्रहाभावात् उपपदसंज्ञार्थम् आसेवायाम् इह पुनर्विधिः इति अस्ति। तत्र किमर्थम् एतस्य प्रयोगः इति, तर्हि पौनःपुन्य आभीक्ष्णे अर्थे अस्ति, तथापि आसेवार्थक नमुल् इत्यस्य तत्र किमस्ति, आसेवार्थक नमुल् इत्यस्य एवं नियम तत्र पश्यतु एकवारं। नमुलुक्त एव, तथापि असतिः आसेवार्थक नमुलि, अर्थात् आसेवा इति विशिष्टार्थक नमुल् न भवति इति कृत्वा आभीक्ष्ण्य नमुलः तृतीया प्रभृतीनि इत्यत्र संग्रहाभावात्, कारण तत्र तृतीया प्रभृतीनि इत्यत्र तत्र विकल्पे अन्यतरस्यामिति वैकल्पिक समास विषये एतस्य अंतर्भावः नास्ति इति कृत्वा उपपदसंज्ञार्थम् आसेवायाम् इह पुनर्विधिः। तत्र तृतीया प्रभृतीनि अन्यतरस्याम् इति सूत्रस्य संग्रहे इत्यत्र संग्रहाभावात् तत्र वैकल्पिकमस्ति, तत्र नास्ति इति कृत्वा तत्र किं भवति, तत्र विशेषतया तस्य अंतर्भावनिमित्तं तत्र आसेवायाम् इति इह पुनर्विधिः इति अस्ति। अर्थात् तृतीया प्रभृतीनि अन्यतरस्याम् इति तत्र वैकल्पिकविधि समासविधिः अस्ति। तत्र तेन सूत्रेण अत्र समासः भवितुं न अर्हति, तत्र संग्रहः न भवति। अतः द्वितीयान्त उपपदसंज्ञा निमित्तं तत्र किम् अस्ति, एतस्य सूत्रे, अस्मिन् सूत्रे आसेवा इति पुनः नमुल् विधि तत्र कृतमस्ति। अन्यथा किं भवति, आभीक्ष्ण्यार्थक नमुल् यद् भवति तेन एतस्य सूत्रस्य ग्रहणं न भवति। कस्य सूत्रस्य, तृतीया अन्यतरस्याम् इति सूत्रस्य ग्रहणं न भवति। कारणम् आभीक्ष्णे नमुल् इत्यत्र द्वितीयान्तस्य वा भवतु अथवा सप्तम्यन्तस्य वा भवतु, तथा निर्देशः नास्ति, तत्र तदस्ति। तत्र निर्देशः नास्ति इति कृत्वा तत्र उपपदसंज्ञा न भवति। उपपदसंज्ञा न भवति, तेन कारणेन तृतीया प्रभृतीनि अन्यतरस्याम् इति सूत्रेण तत्र वैकल्पिक समासः अपि न भवति।
तर्हि अत्र उपपदसंज्ञा अनन्तरं वैकल्पिकसमासः एतत् निमित्तं तत्र विशेषतया आसेवा इति अत्र सङ्ग्रहणं कृतमस्ति इति तस्य विवरणमस्ति। तावदेव तस्य विवरणमस्ति। तदनन्तरम् अन्यत् सर्वं तस्य उदाहरणानि सन्ति। यद्यपि आभीक्ष्णे नमुल् उक्त एव तथापि असदिः आसेवार्थकनमुलि आभीक्ष्ण्यनमुलः तृतीया प्रवृत्तीनि इत्यत्र सङ्ग्रहाभावात् उपपदसंज्ञार्थम् आसेवायाम् इह पुनर्विधिः इति उक्तं तत्र। एतावत्पर्यन्तं तस्य विवरणम् उक्त्वा उदाहरणं प्रति गच्छति। गेहानुप्रवेशमास्ते इति। तत्र गेहानुप्रवेशमास्ते इति गेहं गेहम् अनुप्रवेशम् इति तत्र अस्ति। वैकल्पिकविधिः अस्ति, विकल्पविधिः अस्ति। तत्र एवमस्ति, गेहम् इति कर्म अस्ति। अनु प्र उपसर्गपूर्वक विश धातु अत्र विषयः अस्ति। आस धातोः अनुप्रयोगः अस्ति। तर्हि कथं भवति? गेह अम् अनु प्र विश अनन्तरम् अम् इति स्थितिः अस्ति। गेह इति भवति, अम् भवति, पुनः किं भवति? अनु इति भवति, प्र इति उपसर्गः भवति, अनन्तरं विश इति धातु भवति। तस्मात् अनेन सूत्रेण इति स्थितिः अस्ति। एवं स्थितिः, स्थितिपर्याप्ता अस्ति। अन्यत् सर्वं भवन्तः कर्तुं शक्नुवन्ति। अनुप्रविश अम् अनुप्रवेशम् इति भवति विश धातु। गेहम् अनुप्रवेशम् इति देहम् अनुप्रवेशम् इति तत्र एकम् अस्ति। तर्हि एव समासः भवति आसेव अर्थे। तत्र समासः भवति अनुप्रवेशम् इति भवति। तत्र नमुलन्तशब्दः इति कृत्वा तत्र एवं प्रयोगः भवति। अनुप्रवेशम् आस्ते इति भवति। तत्र पुनः किम् अग्रे पश्यामः। गेहं गेहम् अनुप्रवेशम् इति अस्ति। एतत् सर्वं द्वित्वविप्सयोः इति भवति चेत् तत्र द्वित्वं भवति। कारणं तत्र पश्यतु, यदा गेहं गेहम् अनुप्रवेशम् इत्यपि तत्र द्वित्वं भवति आभीक्ष्णार्थे, गेहम् अनुप्रवेशम् अनुप्रवेशम् इत्यपि द्वित्वं भवितुमर्हति यदि समासः न भवति चेत्। कारणं तत्र समासः विकल्पसमासः, विकल्पेन समासः। समासपक्षे तु पुनः द्वित्वस्य आवश्यकता नास्ति। गेहम् अनुप्रवेशम् इति कारणं सः अर्थः समासेन उक्तः, उक्तार्थानाम् अप्रयोगः इति कृत्वा पुनः तत्र द्वित्वं नास्ति। यत्र समासः नास्ति तत्र किं भवति? नित्यवीप्सयोः इति तत्र किं भवति? द्वित्वं भवति। तस्मादेव गृहं गृहं गेहं गेहम् अनुप्रवेशम् इति भवति। तस्य यदि वीप्सां दर्शयति अथवा अनुप्रवेशस्य वीप्सा यदि दर्शयति, गेहम् अनुप्रवेशम् अनुप्रवेशं गृहं गत्वा गत्वा इति भवति। अन्यथा गृहं गृहं गत्वा इति भवति। उभयदापि तत्र भवितुमर्हति। एवं गेहानु, तर्हि प्रथमम् उदाहरणं विशुधातोः। द्वितीयम् उदाहरणमस्ति, कस्य अस्ति? प्रपादम् इति अस्ति। पत्ल पतनै इति धातोः उदाहरणमस्ति। पत्ल धातु पतनै इति धातु, तस्य उदाहरणमस्ति गेहानुप्रपादम् इति। तृतीयम् उदाहरणं पद धातु अस्ति, पद धातोः अस्ति तत्र अनुप्रपादं, सर्वं समानमस्ति। चतुर्थम् उदाहरणमस्ति स्कन्दिरगतिशोषणयोः इति। स्कन्दिरगतिशोषणयोः इति गेहानुस्कन्दं, सर्वेषामपि अर्थः समानः। गृहं गत्वा गत्वा इत्येव अर्थः अस्ति। गृह गेहानुस्कन्दं, गेहानुप्रपादं, गेहानुप्रपातं, गेहप्रवेशम् इति उदाहरणानि सन्ति।
असमासे तु गेहस्य नमुलन्तस्य च पर्यायेण द्वित्वम् तदेव तत्र उक्तं गेहं गेहम् अनुप्रवेशम् गेहम् अनुप्रवेशम् अनुप्रवेशम् इति यत्र समासः न भवति तत्र गेहस्य द्वित्वं भवितुमर्हति गेहस्य द्वित्वं भवितुमर्हति नित्यविप्सयोः इति द्वित्वं भवति चेत् गेहं गेहम् अनुप्रवेशम् इति भवति कदाचित् नमुलन्तस्यापि भवितुमर्हति नमुलन्तस्य भवति चेत् गेहम् अनुप्रवेशम् अनुप्रवेशम् इति भवति तदेव एतस्य वाक्यस्य उदाहरणं पूर्वमेव आगतमस्ति पर्यायेण द्वित्वम् इति तेन पुनः तस्य विवरणस्य आवश्यकता नास्ति एतावदेव एतस्य सूत्रस्य विवरणमस्ति तत्र एवम् इदं सूत्रम् अत्र समाप्तं पुनः एकवारं पश्यामः पठामः दीर्घविवरणमस्ति एतस्य विशिपदिपदिस्कन्दां व्याप्यमाना सेव्यमानयोः इति द्वितीयायामित्येव द्वितीयान्ते उपपदे विष्यादिभ्यः नमुल् स्यात् व्याप्यमाने आसीव्यमाने च अर्थे गम्ये गेहादिद्रव्याणां विष्यादिक्रियाभिः साकल्येन सम्बन्धः व्याप्तिः इति प्रथम व्याप्यमानस्य अर्थः क्रियायाः पौनःपुण्यम् आसेवायाम् इति नित्यविप्सयोः इति द्वित्वं तु न भवति समासेनैव स्वभावतः तयोः उक्तत्वात् यद्यपि आभीक्ष्णे नमुलुक्त एव तथापि असदिः आसेवार्थकनमुली आभीक्ष्ण्यनमुलः तृतीया प्रभृतीनि इत्यत्र संग्रहाभावात् उपपदसंज्ञार्थम् आसेवायाम् इह पुनर्विधिः गेहानुप्रवेशम् आस्ते गेहं गेहम् अनुप्रवेशम् गेहम् अनुप्रवेशं अनुप्रवेशम् एवं गेहानुप्रपातं गेहानुप्रपादं गेहानुस्कन्दम् इति असमासे तु गेहस्य नमुलन्तस्य च पर्यायेण तत्र द्वित्वम् इति अस्ति अस्य तितृदृशोः क्रियान्तरे कालेषु इति अन्तिमं सूत्रम् तत्र एवमस्ति अस्यति तृष तृप तृष क्षम्यताम् अस्यति तृषोः इति अस्ति अस्यतिश्च तृष च अस्यति तृषौ इति अस्ति तत्र एवमस्ति तयोः अस्यति तृषोः इति क्रियाम् अन्तरयति इति क्रियान्तरः क्रियाम् अन्तरयति इति क्रियान्तरः तस्मिन् इति क्रियान्तरे क्रियायाः व्यवधानम् इत्यर्थः क्रियान्तरं नाम क्रियायाः व्यवधानम् इति क्रियाम् अन्तरयति व्यवधत्ते इति क्रियान्तरः तस्मिन् धात्वर्थे वर्तमानात् अस्यतेः तृष्यतेश्च कालवाचिषु द्वितीयान्तेषु उपपदेषु नमुल् स्यात् इति सूत्रार्थः कथमस्ति तस्मिन् धात्वर्थे इत्युक्ते क्रियायाः व्यवधाने वर्तमाने सति अस तृष धातोः द्वितीयान्त कालवाची शब्दे उपपदे नमुल् स्यात् इत्यर्थः तत्र एवमस्ति तत्र अस धातु अस्यतीति अस धातोः ग्रहणं तत्र अस्ति तृष धातु तत्र क्रियान्तरे तत्र क्रियान्तरेण क्रियान्तरस्य प्रतीति यत्र भवति यदा उदाहरणाय वयं पश्यामः द्व्यहात्यासं गाः पाययति इति अस्ति तत्र द्व्यः यदा दिनद्वयस्य अन्तरे गवां किं ददाति जलं ददाति पाययति इत्यर्थः तत्र तदेव द्व्यहात्यासं तत्र द्व्यः अम् अति अस् इति द्व्यहात्यासं गाः पाययति तत्र किमस्ति तत्र क्रियान्तरं स्पष्टमस्ति तत्र क्रिया अन्तरं दृष्टमस्ति तत्र असि इति अस् धातु इति एका क्रिया अनन्तरम् अपरक्रिया भिन्ना अस्ति क्रियान्तरं स्पष्टम् तर्हि तत्र क्रियान्तरस्य अत्र वाक्ये क्रियाद्वयं तर्हि क्रियान्तरस्य स्पष्टप्रतीतिः अस्ति इति कृत्वा तत्र द्वितीयान्तशब्दः अस्ति तर्हि क्रियान्तरं
तस्मिन् धात्वर्थे क्रियान्तर धात्वर्थे वर्तमानाद् अस्य तेः अस्य ते अनन्तरं तृष्यतेश्च कालवाचिषु द्वितीयान्तेषु उपपदेषु नमुल् स्यात्। तत्र एवमस्ति द्व्यहनि इति कालवाचकशब्दः। अह शब्दः कालवाचकशब्दः द्व्यः इति अस्ति। तत्र द्व्यः अम् अति इति उपसर्गः अस् इति धातु तस्मात् अनेन सूत्रेण नमुल्। वेगेन कथयामि यत् समापयामः वयम् अत्र। तत्र किं किम् अस्ति द्व्यः इति भवति द्वितीया अस्ति अम् अपि इति उपसर्गः अस् धातु अनेन सूत्रेण नमुल् एवं। तर्हि तत्र किं भवति तत्र अति अस् इति तत्र नमुल् प्रत्ययः भवति उपधा वृद्धि भवति उपधा वृद्धि भूत्वा अत्यासम् इति रूपं भवति। अति अस् अम् अस् इत्यस्य अकारस्य अत उपधायाः इति वृद्धि भवति आ भवति। तर्हि अति आस अत्यास अम् अत्यासम् इति द्व्यहत्यासम् इति भवति। द्व्यहतर्षम् इति अपरम् उदाहरणं। तत् तृषधातोः द्व्यहतर्षम् इति उदाहरणं भवति। समानविषयः द्व्यहतर्षम् इति एवं भवति। तृषा पिपासायां ञि तृषा पिपासायाम् इति धातुः। अत्यसनेन तर्षणेन च गवां पानक्रिया व्यवधीयते। तत्र एवमस्ति अत्यसनेन तर्षणेन च गवां किं भवति तत्र दिनद्वयं तितृक्षा भवति गवां तदनन्तरं जलं पाययति। तर्हि उभयत्रापि तत्र किमस्ति एकवारं पाययति तदनन्तरं दिनद्वयानन्तरं पुनः पाययति। तर्हि द्व्यहम् अतिक्रम्य पुनः पाययति इत्यर्थः। अद्य पाययित्वा द्व्यहम् अतिक्रम्य पुनः पाययति इत्यर्थः। तर्हि तत्र व्यवधानमस्ति क्रियायाः। तत्र व्यवधानमस्ति क्रियायाः व्यवधानमस्ति अर्थात् एकवारं तद् भवति पुनः तद्दिनद्वयं नास्ति तदनन्तरं पुनः पाययति इति क्रियाव्यवधानं तत्र भवति। तदेव अत्यसनेन तर्षणेन च गवां पानक्रिया व्यवधीयते तत्र व्यवधानं भवति। अद्य पाययित्वा द्व्यहम् अतिक्रम्य पुनः पाययति इत्यर्थः। एतस्य भावार्थः एवं भवति। किं द्व्यहतर्षं पाययति अथवा द्व्यहमत्यासं पाययति इत्युक्ते अद्य पाययित्वा पुनः दिनद्वयानन्तरं जलं पाययति इत्यर्थः। तर्हि तत्र व्यवधानमस्ति तदेव तत्र तस्य भावः। एतावदेव तस्य विवरणमस्ति। शान्तिमन्त्रेण सर्वे भवन्तु सर्वे भद्राणि मा कश्चित् दुःखभाग्। ओम शांति शांति।